ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरवे सर्वलोकानां विषये भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। शङ्करं शङ्कराचार्यं केशवं बादरायणम् सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयम् नमामि भगवत्पादं शङ्करं लोकशङ्करम्। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तमा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। नत्वा श्रीभारती तीर्थविद्यारण्यमुनीश्वरो नत्वा श्रीभारती तीर्थ विद्यारण्यमुनीश्वरो अधीमहे पञ्चदशीं कैवल्यपदसिद्धये अधीमहे पञ्चदशीं कैवल्यपदसिद्धये। चित्रदीपप्रकरणम् दशमः श्लोकः। संसारः परमार्थोऽयं संलग्नस्वात्मवस्तुनि संसारः परमार्थोऽयं संलग्नस्वात्मवस्तुनि इति भ्रान्तिरविद्या स्यात् विद्यैषा निवर्तते। इति भ्रान्तिरविद्या स्यात् विद्ययैषा निवर्तते। आत्मा भासस्य जीवस्य संसारो नात्मवस्तुनः आत्मा भासस्य जीवस्य संसारो नात्मवस्तुनः इति बोधो भवेद्विद्या लभ्यते सो विचारणात्। इति बोधो भवेद्विद्या लभ्यते सो विचारणात्। सदा विचारयेत् तस्मात् जगत्
परात्मनः। तदा सदा विचारयेत् विचारये तस्मात् तस्मात् जगज्जीवपरात्मनः। जगज्जीवपरात्मनः। जीवभाव जगद्भावबाधे स्वात्मैव शिष्यते। जीवभाव जीवभाव जगद्भाव ये जगद्भावबाधे स्वात्मैव स्वात्मैव शिष्यते। शिष्यते। न प्रतीतिस्तयोर्बाधः किन्तु मिथ्यात्वनिश्चयः। न न प्रतीतिस्तयोर्बाधः प्रतीतिस्तयोर्बाधः किन्तु किन्तु मिथ्यात्वनिश्चयः। मिथ्यात्वनिश्चयः। नो चेत् सुषुप्तिमूर्च्छादौ मुच्येता यत्नतो जनः। नो नो चेत् चेत् सुषुप्तिमूर्च्छादौ सुषुप्तिमूर्च्छादौ मुच्येता मुच्येतायत्नतो यत्नतो जनः। जनः। परमात्मावशेषोऽपि तत्सत्यत्वविनिश्चयः। परमात्मावशेषोऽपि परमात्मावशेषोऽपि तत्सत्यत्वविनिश्चयः। तत्सत्यत्वविनिश्चयः। न जगद्विस्मृतिर्नो चेज्जीवन्मुक्तिर्न सम्भवेत्। न नो जगद्विस्मृतिर्नो जगद्विस्मृतिर्नो चेत् चेत् जीवन्मुक्तिर्न जीवन्मुक्तिर्न सम्भवेत्। सम्भवेत्। भ्रान्तिः अविद्या इति कथ्यते। भ्रान्तिः का इति पृच्छेत् दृश्यमानम् इदं जगत् सत्यं तथा इदं स्वात्मवस्तुनि संलग्नः इति या बुद्धिः अस्ति सा भ्रान्तिः। आत्मा नित्य शुद्ध मुक्त स्वभावः। तस्मिन् आत्मनि संसारस्य कल्पना अविद्या। अविद्यायाः निवृत्तिः विद्यया एव भवति। अतः उच्यते विद्यैषा निवर्तते अविद्या। विद्या का इति पृच्छेत् दशमश्लोके अविद्या का इति उक्तम्। एकादशतमश्लोके विद्या का इति पृच्छेत् तस्य उत्तरं विद्यारण्यमुनिः वदति यत् आत्मा वास्तविकतया असंसारी एव। असंसारी आत्मा। अविद्यात्मकस्य आत्मभासस्य जीवस्य एव संसारः। एषः बोधः विद्या। संसारः न आत्मवस्तुनः, संसारः आत्माभासस्य जीवस्य इति बोधः विद्या। उक्त्वा अनन्तरम् आचार्यः वदति विद्यायाः उपायः कः इति। एषा विद्या कथं लभ्यते? विचारणात्। शास्त्रविचारेण एव विद्या लभ्यते। असो विद्या लभ्यते। शास्त्रमेव प्रमाणं। प्रमाणविचारं विना आत्मज्ञानं कथं लभ्यते? न। अतः उच्यते वस्तुशुद्धे विचारेण इति शंकर भगवत्पादाः विवेक चूडामण्यामपि वदन्ति। अतः विचारयेत्, सदा विचारयेत्। जगज्जीव परात्मनः
स्वरूपं विचारयेत्। जगद्भावः कः, जीवभावः कः, परमात्मनः भावः स्वरूपं स्वरूपं किम् इति विचारयेत्। विचारं कृत्वा जीवभाव जगद्भाव भादे सति न इति नेति नेति प्रक्रियया जीवभावः जीवभाव भादे जगद्भाव भादे सति अन्ते कः विष्यते, सः एव आत्मा स्वात्मा एव अवशिष्यते, शिष्यते अवशिष्यते। अत्र प्रश्नः उदेति यत् बाधः कृतः, यदि जगतः बाधः कृतः तर्हि तत्र बाधः इति युक्ते जगतः अप्रतीतिः बाधः वा, लोपः बाधः वा। बाधः इत्युक्ते जगतः अप्रतीतिः, जगतः अदृश्यत्वं लोपः बाधः वा इति प्रश्नः उदेति। तस्य उत्तरम् आचार्यः स्वयमेव वदति यत् जीवभाव जगद्भावयोः, तयोः जीवभावस्यापि जीवभाव जगद्भावयोः बाधः न अप्रतीतिः किन्तु मिथ्यात्वनिश्चयः। अप्रतीतिः इत्युक्ते अदृश्यत्वं, लोपः। यदा ज्ञानं भवति परमात्मा एव अवशिष्यते तर्हि जीवस्य लोपः भवति वा, जगतः लोपः भवति वा न, किन्तु मिथ्यात्वनिश्चयः। इदं जगत् मिथ्या, जीवभावः मिथ्या इति मिथ्यात्वनिश्चयः एव बाधः इति। दृश्यमानमिदं जगत् मिथ्या, पारमार्थिकदृष्ट्या ब्रह्म एव सत्यं, ब्रह्म एव अस्ति, तदेव सत्यं। नाम रूपात्मक जगत् असत् मिथ्या, जीवः अपि जीवत्वम् अपि मिथ्या, तदेव अप्रतीतिः इति उच्यते। अप्रतीतिः एव बाधः इति उच्यते। अप्रतीतिः एव बाधः चेत् सुषुप्तिमूर्छादौ जीवः, संसारी जीवः मुक्तः भवेत्, प्रयत्न विना अयत्नतः मोक्षसिद्धिः भवेत्। सुषुप्तौ मूर्छादौ। तस्य उत्तरमाचार्यः वदति भाव भादे सति परमात्मा एव शिष्यते अवशिष्यते, परमात्मावशेषः तत्सत्यत्व विनिश्चयः। परमात्मा एव सत्यमिति सत्यत्वं, यत् सत्यं परमात्मा एव सत्यं, सत्यत्व विनिश्चयः दृढनिश्चयः एव, परमात्मा एव सत्यमिति दृढनिश्चयः एव सत्यत्व विनिश्चयः, न तो जगत् विस्मृतिः। जगत् विस्मृतिः तत् न तो सत्यत्व विनिश्चयः। सुषुप्तौ जगतः अनुभवः न भवति, इत्युक्ते जगतः विस्मृतिः भवति। तत्तु जगत् विस्मृतिः एव, तत्तु अज्ञानमेव। तत् न तु परमात्मावशेषः। यदि जगद्विस्मृतिः परमात्मावशेषः भवति तर्हि मुक्तिः न संभवति, जीवन्मुक्तिः न संभवेत् इति आचार्येण स्पष्टरूपेण उक्तम् अस्ति।
परमात्मावशेषः एव तत्सत्यत्वनिश्चयः न तो जगत् विस्मृतिः। जगत् भवतु न भवतु, किन्तु बाधे सति कः अवशिष्यते? ईश्वरः ब्रह्म एव अवशिष्यते, परमात्मा एव अवशिष्यते। अतः एव ज्ञानप्राप्त्यानन्तरमपि ज्ञानी लोके भवति एव, तत्र ज्ञानिनः लोपः भवति, तस्य जगत् विस्मृतिः न भवति। लोके एव उषित्वा व्यवहारं करोति, तेन एव संप्रदायः ज्ञानोपदेशः संभवति। अतः यदि जगत् विस्मृतिः परमात्मावशेषः मोक्षः भवति, तर्हि जीवन्मुक्तिः न सिद्ध्यति इति युक्त्या आचार्यः अत्र शास्त्र अनुमित युक्त्या आचार्यः स्पष्टतया उक्तवान् यत् जीव भाव जगत् भाव बाधे परमात्मा एव अवशिष्यते। परमात्मा एव अवशिष्यते, परमात्मा एव सत्यः। इदं जगत् जीवः अपि मिथ्या। जीवः तु आत्माभासः, चिदाभासः एव जीवः। चिदाभासस्य सत्यत्वं नास्ति। ब्रह्मचैतन्यस्य प्रतिबिम्बः एव चिदाभासः। अन्तःकरणे ब्रह्मचैतन्यस्य प्रतिबिम्बः एव चिदाभासः, सः एव जीवः इति उच्यते। अतः जीवस्य स्वरूपं ब्रह्म, जगतः स्वरूपमपि ब्रह्म। स्वरूप विचारेण ज्ञातुं शक्यते जीवस्य स्वरूपं ब्रह्म। जगतः नामरूपात्मक जगतः बाधे ब्रह्म एव अवशिष्यते इति, परमात्मा एव अवशिष्यते इति या निश्चयात्मिका बुद्धिः वर्तते, तदेव ज्ञानं विद्या इति। धिया एव अविद्यायाः निवृत्तिः भवति, मोक्षः सिद्ध्यति, जीवन्मुक्तिः सम्भवति इति स्पष्टतया उक्तम्। इदानीं 15तमः श्लोकः। परोक्षा च परोक्षेति विद्या द्वेधा विचारजा। परोक्षा च परोक्षेति विद्या विद्या द्वेधा द्वेधा विचारजा। विचारजा। तत्र परोक्षविद्याप्तो विचारोऽयं समाप्यते। तत्र परोक्षविद्याप्तो परोक्षविद्याप्तो विचारोऽयं विचारोऽयं समाप्यते। समाप्यते। परोक्षा च अपरोक्षा इति विद्या द्वेधा विचारजा। तत्र अपरोक्ष विद्याप्तो, परोक्ष विद्याप्तौ इति भवितव्यं। तत्र विद्याप्तौ, तत्र परोक्ष विद्याप्तौ विचारः अयं विचारः समाप्यते। भवतु। पूर्वश्लोके आचार्येण उक्तं विचारणात् लभ्यते असौ विद्या, विचारणात् एव लभ्यते इति पूर्वश्लोके उक्तम्। अतः विचारस्य
आवश्यकता, विचारस्य आवश्यकता प्रतिपादितमस्ति। अत्र विद्यायाः द्वैविध्यं प्रकटयति आचार्यः। तथा विद्यायाः विचारस्य कस्यां स्थितौ विचारस्य समाप्तिः भवति इति अपि आचार्यः अस्मिन् श्लोके वदति। पश्यतु, विद्या, या विद्या सा विमुक्तिः इति वाक्यमपि अस्ति। विद्यया विन्दते अमृतम् इति केनोपनिषद्वाक्यम्। विचारेण या विद्या उत्पद्यते सा एव विद्या। विद्यया विचारेण या विद्या उत्पद्यते, तस्याः विद्यायाः अपि द्वौ स्तरौ भवतः। परोक्ष विद्या, परोक्षा इति श्रीलिंग शब्दः, अपरोक्षा इति परोक्ष ज्ञानम् अपरोक्ष ज्ञानम्। मुण्डक उपनिषदि अपि उक्तं किल, परोक्ष ज्ञानम् अपरोक्ष ज्ञानम्। परोक्ष ज्ञानं परः अक्ष्णः परः परोक्षः, परोक्ष ज्ञानम्। विद्या पराविद्या पराविद्या च इति द्वेधा भवति इति उपनिषत् वाक्यम्। तत्र पराविद्या अपराविद्या। अपराविद्या का इति पृच्छेत्। चत्वारः वेदाः षडङ्गानि एते सर्वे अपराविद्याः एव। येन विद्यया तत्त्वज्ञानं भवति सा एव पराविद्या, मोक्षः सिद्ध्यति सा एव पराविद्या इति। यदा जिज्ञासुः शास्त्राणि पठति, किमर्थं शास्त्राणि पठति? ज्ञानप्राप्ते। पठति इत्युक्ते गुरुमुखात् गुरोः मुखात् श्रवणं करोति। कृत्वा ब्रह्म सत्यं जगन्मिथ्या, परमात्मतत्त्वं ब्रह्म तत्त्वम् अस्ति इति बुद्धौ दृढविश्वासः भवति। तदेव बुद्धौ दृढविश्वासः भवति ब्रह्म अस्ति इति। तदेव ब्रह्मज्ञानं, परोक्षज्ञानं, परोक्ष विद्या इति। एतत् ज्ञानमेव परोक्ष ज्ञानं, ब्रह्म अस्ति। ब्रह्म सत्यं जगन्मिथ्या इति कार्यकारणप्रक्रिया, पंचकोश प्रक्रिया इति प्रक्रिया आचार्येण श्रुत्या अपि उक्तम्। अतः ब्रह्म अस्ति इति ज्ञानं भवति। तत् ज्ञानमेव परोक्षज्ञानं, ब्रह्म अस्ति। परोक्षज्ञानं कथं सिद्ध्यति? श्रवणद्वारा, मननद्वारा। मननं कृत्वा श्रवणमननयोः परोक्षज्ञानं सम्भवति। श्रवणकाले ज्ञानं भवति। मननं कृत्वा संशयनिवृत्तिः भवति। ये संशयाः वर्तन्ते मनसि, श्रवणकाले उत्पद्यन्ते, ते सर्वे नश्यन्ति मननेन। प्रमाण आशंका भवति, प्रमेय आशंका भवति, ते सर्वे संदेहाः संशयाः निवृत्तिः भवति। तेन दृढज्ञानं भवति ब्रह्म अस्ति।
किन्तु ब्रह्म अनुभवः अस्ति वा इति पृच्छेत् ब्रह्म अनुभवः इत्युक्ते तत् ब्रह्म अहमस्मि इति साक्षात्कारः ब्रह्म साक्षात्कारः तत् न भवति प्रथमस्तरे सा परोक्षविद्या परोक्षा इति उच्यते यदा सः एव जिज्ञासुः साधकः ध्यानेन निधिध्यासनेन निरन्तरनिधिध्यासनेन श्रवणं मननम् अनन्तरं निधिध्यासनं तेन तद्ब्रह्म अहम् एव इति आत्मसाक्षात्कारं प्राप्नोति स्वात्मरूपेण परमात्मतत्त्वं भवति इति साक्षात् करोति तदा एव तत् ज्ञानम् एव अपरोक्षज्ञानम् इति कथ्यते अपरोक्षज्ञानम् अत्र एव जीवात्मा परमात्मनोः अभेदज्ञानं लभ्यते सा एव अनुभूतिः इति तद्ब्रह्म अहमस्मि इति अनुभूतिः तत्तु न तु नूतन अनुभूतिः सर्वदा अनुभूयते एव अनुभव ब्रह्मानुभवः न तु विषयवत् भवति तत्तु सर्वदा ब्रह्मानुभूतिः वर्तते एव किन्तु तद्ब्रह्म अहमस्मि इति यत् ज्ञानं संशय विपर्यय रहित ज्ञानं भवति तज्ज्ञानमेव परोक्षज्ञानम् अपरोक्षज्ञानं क्षम्यताम् अपरोक्षज्ञानं यत् पूर्वं परोक्षम् इदानीम् अपरोक्षं भवति ब्रह्म तु नित्य अपरोक्षः एव न तु प्रत्यक्षः न तु परोक्षः किन्तु विचारेण प्रथमं परोक्षज्ञानं पश्चात् अपरोक्षज्ञानं सम्भवति यदा अपरोक्षज्ञानं सम्भवति तदा एव विचारः समाप्यते कश्चन पृच्छति अयं विचारः कति दिनानि करणीयानि कदा समाप्तिः भवति विचारस्य समाप्तिः कदा भवति तत्र आचार्यः वदति तत्र अपरोक्षविद्याप्तौ इति तत्र विद्यायाः आप्तौ अयं विचारः समाप्यते परोक्षविद्या अपरोक्षविद्या that knowledge born of the avantara vakya of the Shruti is paroksha jnanam brahma asti सृष्टि प्रकरणे सृष्टि प्रकरणं जगत् सृष्टिः कथं भवति इति उपनिषदि उच्यते जगत् सृष्टिः तेन ब्रह्म अस्ति इति ज्ञानं भवति तत् ज्ञानं that knowledge born of avantara vakyam is paroksha jnanam Mahavakya gives aproksha vidya tat brahma tvam asi Mahavakya reveals ekatvam Jiva Brahma Aikya Bodhaka Vakyam Mahavakyam Kandartha Bodhaka Vakyam Mahavakyam Mahavakya Janya Jnanam Aproksha Jnanam Mahavakyam Pratipadayati Aham Brahma Asmi iti I and Brahma are one and the same Tad Brahma Aham Asmi iti
ज्ञानं येन वाक्येन भवति तद्वाक्यं महावाक्यम्. All Mahavakya, many Mahavakyas are there. I am Atma Brahma, Tat Tvamasi, Aham Brahmasmi, Prajnanam Brahma, iti Prasiddhani Mahavakyani, that we have seen in the previous chapter. In addition to the many Mahavakyas, even in Gita also, these Mahavakyas gives rise to Paroksha Jnanam. All the other statements give rise to this Paroksha Jnanam. Mahavakya gives rise to Aparoksha Jnanam. Other statements of the Shruti gives rise to Paroksha Jnanam. So, Paroksha Jnana, Paroksha Vidya. Or we can put it another way also. Vachyartha of Tvam-pada and Tat-pada is Paroksha Vidya, Paroksha Jnanam. Lakshyartha of Tvam-pada and Tat-pada is Aparoksha Vidya. Vachyartha Jnanam, Paroksha Jnanam. Lakshyartha Jnanam, Aparoksha Jnanam, Aparoksha Vidya. Or we can put it in another way also. When the mind of the sadhaka is not prepared, then knowledge takes place, seeming knowledge takes place in the mind. Because Shravanam nothing but the words, Upadesha, the words create Jnanam. So Shabda Janyam. Kimapi bhavatu Jnanam, Kimapi Jnanam bhavatu Shabda Janyam. Jnanam is born of words. I say something, then there is corresponding vritti. The mind, Jnanam happens. Vritti Jnanam, Paroksha Jnanam. Some knowledge happens. So when the mind of the person, when the sadhaka is not ready, some Jnanam happens listening to the Shruti, Paroksha Jnanam. And the person has got, being a sadhaka, bhakti, shraddha towards the Guru and as well as shraddha, the Shastram. Therefore, shraddha purvaka, shravanena, janya, jnanam, Paroksha Jnanam. We can put it that way. The Paroksha Jnanam. But there is only one Jnanam, that Jnanam, which is really called Jnanam, Aparokshanam, Yena, Jnanena Eva, Vicharaha Samapyate, Vicharasya Param Bhavasidyati, Ataha Vicharaha Samapyate. That Jnanam kim Aparoksha Jnanam. Ataha Uchyate, Kada Vicharaha Samapyate iti Prachet, Aparoksha Vidya, Aptau Praptau, Ayam Vicharaha, Aptau Satyam, Sati Sattami, it is. Aparoksha Vidyaptau, Vidyayaha Aptau Satyam, Ayam Vicharaha Samapyate. So, Aparoksha Jnanam. So, Aparoksha Jnanam yada sambhavati tada eva vicharaha samapyate. Samsara, why we say this? There's a reason also. Samsara, why we say Aparoksha Vidyaptau vicharaha samapyate. Aparoksha. Samsarasya anubhavaha. Aparokshaha, Parokshaha. It is Aparoksha. It is Aparoksha. Aham Dukhi, Aham Sukhi. Iti Aham Sukhi, Aham Dukhi, Aham Manushyaha, Aham Bandhaha. Iti Upadi Drishtya. Upadi Drishtya tad Brahma eva Upadya Parichinnam Brahma eva Samsari iva bhavati. Upadi, Yashti Upadi. Yashti Upadya Paramatma eva Jivaha iva bhavati. Ataha
संसारः जीवसृष्टिः which is experienced in samsara is experienced by us, therefore aparoksha. Ataha aparoksha nivrityartam, to remove aparoksha samsara anubhava. For that it is not enough to have paroksha jnanam. Paroksha jnanena aparoksha samsara anubhavasya nivrittihi katam bhavati na ataheva aparoksha jnanam. Because avidya is centered on I, therefore vidya also must be centered on I. In other words, to put it in the language of Swamiji, I am the problem, I am the solution. How beautiful the insight in this statement. I am the problem, that is, avidya is centered on me. This avidya is not somewhere, it is centered on I. Therefore, solution is how can by paroksha vidya, paroksha jnanam, how can we remove this avidya which is centered on I? That also has to be aparoksha. So aham samsari iti aparoksha anubhavaha. Therefore, the correction has to take place only on I. Therefore, aparoksha vidya, aparoksha jnanam. Aparoksha vidya vidyayaha aptau praptau satya eva ayam vicharaha samapyate. So therefore, tayoho paroksha paroksha yoho madhye यदा अपरोक्ष विद्यायाः आप्तिः प्राप्तिः भवति तदा एव विचारः समाप्यते. Then only samapti. Why? Because the result is accomplished. Then only, therefore, vichara ends. That's why palam paryaptam, palam paryantam, palam prapti paryantam vicharaha kuryat. So vicharaha is a sadhanam. Paroksha jnanam, aparoksha jnanam is sadhyam. Vicharaha sadhanam, aparoksha jnanam sadhyam. Yavat paryantam aham brahma iti aparoksha sakshatkaraha na siddhyati. Tavat paryantam punah punah vicharaha karaniyaha eva. Samaptihi ityukte vishrantihi. यदा अपरोक्ष ज्ञानं प्राप्यते तदा एव विचारः स्वतः एव समाप्यते. What is there to inquire? यतः अविद्या मूलं नष्टा भवति. साधकः कृतकृत्यः भवति, कृतकृत्यता जायते, अतः विचारः समाप्यते. परं तत्त्वं ज्ञातव्यम् इति किमपि न अवशिष्यते. अतः विचारः समाप्यते. सर्वं कर्म किलं पार्थ ज्ञाने परिसमाप्यते इति गीतायामपि भगवता उक्तं. ज्ञाने परिसमाप्यते, समाप्यते, परिसमाप्यते. We can connect 4th chapter Gita 33rd श्लोक. अतः वक्तुं शक्यते यत् इयं यात्रा तत्त्व विचार यात्रा परोक्ष ज्ञानात् आरभ्यते. तस्य समाप्तिः अपरोक्ष ज्ञाने भवति. परोक्ष ज्ञानं बुद्धेः संशयान् दूरीकरोति, नश्यति. अपरोक्ष ज्ञानं हृदयस्य अज्ञानग्रन्थिं भिनत्ति. हृद्यते हृदयग्रन्थिः छिद्यन्ते सर्वसंशयाः क्षीयन्ते चासि कर्माणि तस्मिन् दृष्टे परावरे. तस्मिन् दृष्टे परावरे इत्युक्ते अपरोक्ष ज्ञानम्. अतः
जिज्ञासुना यावत् तावत् पर्यन्तं विचारः कर्तव्यः यावत् अपरोक्षानुभूतिः साक्षात्कारः न जायेत। अतः एषा अपरोक्ष विद्या विचारस्य पराकाष्ठा भवति। विचारजा इति पदमस्ति। विचारजा विद्या विचारेण जायते। विचारेण जायते विद्या, सा विद्या परोक्षा च अपरोक्षा इति द्वेधा। अपरोक्ष विद्या प्राप्तो सत्याम् अयं विचारः समाप्यते। विचारजा इति तत्त्वविचारेण उत्पन्ना वेदांत महावाक्य विचारेण मीमांसया जाता विद्या। विद्या आत्म स्वात्मबोधः आत्मज्ञानं विद्या द्विप्रकारा भवति। परोक्षा परोक्षा इति इत्युक्ते गुरुशास्त्र मुखात् जाता विद्या। अहं ब्रह्म अस्ति इति बुद्धिः, या बुद्धिः सा विद्या परोक्षा विद्या। अपरोक्षा इत्युक्ते तद् ब्रह्म अहमस्मि इति साक्षात्कारात्मकं ज्ञानं। द्वयोः ज्ञानयोः मध्ये अपरोक्ष विद्या अपरोक्ष ज्ञानस्य प्राप्तौ सत्याम् अनुभूतौ दृढीभूतायां सत्यां विचारः समाप्यते। ततः परं विचारस्य का आवश्यकता नास्ति। ततः विचारः समाप्यते इति। टीका। सदा विचारयेत् इति उक्त्या देहपातपर्यन्तं विचार प्रसक्तौ सत्याम् तस्य अवधिम् आह। देहपातपर्यन्तं विचारः कर्तव्या। आसुप्तेः अमृतेः कालं नयेत् वेदान्तचिन्तया इति वेदान्तडिण्डिमे उक्तम् अस्ति। कालं नयेत् वेदान्तचिन्तया देहपातपर्यन्तं till the fall of the शरीर विचारा should be done। विचार प्रसक्तौ सत्यां तस्य अवधिम् आह। तस्य अवधि is vichara, the end of the vichara, till jnanam happens. Till the fall of the body doesn't happen means continue next janma again. So this vichara, that is we will pick up the thread. Bhagunam janmanamante jnanavan mam prapadyate. The vichara has to continue. It will continue in the following janma. Where we left, it will continue. Because nahi kalyanakrat kaschit durgatim tata gacchati. Bhagavan has assured in Gita. Therefore, it will continue. Vichara should get samapti by aproksha vidya in this janma itself. And Bhagavan has said, assured even at the last moment, Yesham Brahmi Sitif Partha Nahinam Prapi Vimugyati Stitva Syam Antakalepi Brahmanirvanam Ichchati iti. Having gained this one, the person is not dead even at the time of death. One gained moksha. So there is all scope for being free. If not also, प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाहा शुचीनां श्रीमतां गेघे योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति देवतां हेतदि दुर्लभतरं लोके जन्म ईदृशम् इति उक्तप्रकारेण पुनः this vichara continues the agrima janma also. So iti acharya beautifully says vicharaha kartavya iti. Then the next shloka. Next shloka Acharya says,
What is paroksha jnanam, aparoksha jnanam? Asti brahmeti chet veda paroksha jnanamev tat. अस्ति अस्ति ब्रह्मेति ब्रह्मेति चेत् चेद्वेद परोक्षज्ञानमेव तत् Aham brahmeti chet veda sakshatkarah sahuchyate. अहं अहं ब्रह्मेति ब्रह्मेति चेद् चेत् वेद वेद साक्षात्कारः स साक्षात्कारः उच्यते विद्या परोक्षा अपरोक्षा इति द्वेधा भवति इति उक्तम्। तयोः लक्षणं कथं निरूप्यते इति पृच्छेत् अत्र आचार्येण स्पष्टीकृतम्। अस्ति ब्रह्म इति चेत् वेद परोक्ष ज्ञानम् एव तत्। अहं ब्रह्म इति चेत् वेद साक्षात्कारः स उच्यते। कश्चित् ब्रह्म अस्ति इति वेद चेत् जानाति चेत् वेद जानाति चेत् तत् परोक्षज्ञानं भवति एव भवति। अहं ब्रह्म अस्मि इति वेद जानाति चेत् सः साक्षात्कारः अपरोक्षज्ञानम् उच्यते। अस्ति ब्रह्म इत्युक्ते परमतत्त्वं परमात्मतत्त्वं सच्चिदानन्दरूपं ब्रह्म अस्ति विद्यते। अस्ति इति चेत् वेद एवं कश्चित् जानाति ब्रह्म अस्ति। श्रुत्याः अवान्तरवाक्येन यत् ज्ञानं जायते ब्रह्म अस्ति इति ज्ञानं श्रवणकाले गुरुमुखात् श्रवणकाले जायते ब्रह्म अस्ति इति तत् ज्ञानं परोक्षज्ञानं। तत्तु केवलं परोक्षमेव, तत्र स्वानुभूतिः नास्ति। तद्ब्रह्म अहम् एव इति सच्चित् आनन्दं ब्रह्म अहमस्मि, मत्तः पृथक् किमपि नास्ति इति चेत् वेद जानाति। यः जानाति निश्चयपूर्वकं संशयरहितं जानाति सः परोक्षज्ञानम् इति उच्यते। सः साक्षात्कारः अपरोक्षानुभूतिः अपरोक्षा विद्या इति उच्यते। यदा कोऽपि जिज्ञासुः वेदान्तशास्त्रस्य अध्ययनं करोति अथवा अध्ययनम् आरभते तदा सः उपनिषद्वाक्यानि शृणोति, श्रुत्वा चिन्तयति। तस्य विचारेण बुद्धौ निश्चयः जायते यत् अस्मिन् संसारे नामरूपात्मक जगतः अतिरिच्य किमपि नित्यतत्त्वं वर्तते, तत् ब्रह्म इति शास्त्रेण कथ्यते। अतः ब्रह्म अस्ति। ईश्वरः अथवा ब्रह्म मत्तः भिन्नः अस्ति, कुत्रचित् अस्ति इति बुद्धिः भवति। तदेव परोक्षज्ञानम्। शास्त्रश्रवणेन प्राथमिकं ज्ञानं परोक्षज्ञानं, ब्रह्म अस्ति इति ज्ञानं। ब्रह्म अस्ति इति ज्ञानं परोक्षं, यद्यपि परोक्षं तथापि तद् ज्ञानम् आवश्यकं भवति। तदेव प्रथमं तदेव जायते। तेन किं सम्भवति, किं प्रयोजनं परोक्षज्ञानेन इति पृच्छेत् ईश्वरः अथवा ब्रह्म नास्ति इति या बुद्धिः पूर्वम् अभवत् तस्याः नाशः भवति परोक्षज्ञानेन। ईश्वरः अस्ति, ब्रह्म अस्ति, अयं संसारः अनित्यः, संसारस्य नश्वरत्वं सिद्ध्यति। तस्य श्रद्धा, तेन ज्ञानेन श्रद्धा उत्पद्यते। किन्तु परोक्षविद्यया दुःखनिवृत्तिः भवति वा न भवति, आत्यन्तिकदुःखनिवृत्तिः न भवति, किन्तु ज्ञानं भवति ब्रह्म अस्ति, ईश्वरः अस्ति। पूर्वं यत् अज्ञानम् आसीत् तस्य नाशनं भवति
सर्वे आरंभे नास्तिकाः एव। परोक्षज्ञानेन ब्रह्म अस्ति ईश्वरः अस्ति इति आस्तिकाः भवन्ति। आस्तिकः भवतु तेन दुःखस्य आत्यन्तिकनिवृत्तिः भवति वा न। परोक्षज्ञानेन ब्रह्म अस्ति इति ज्ञानेन, ईश्वरः अस्ति इति ज्ञानेन, जगत्कारणं ब्रह्म अस्ति इति ज्ञानेन दुःखस्य निवृत्तिः न भवति। तदर्थम् अपरोक्षज्ञानम् अपेक्षते। अपरोक्षज्ञानस्य स्वरूपं किं? तद्ब्रह्म अहमस्मि। यदा सः एव साधकः तीव्रविचारेण निधिध्यासनेन जगतः बाधः तथा जीवस्य बाधं कृत्वा साक्षात् पश्यति। शास्त्रे यत् ब्रह्म वर्णितं तद् ब्रह्म अहमस्मि, मत्तः किमपि नास्ति, अहं प्रत्यहात्मा एव, अंतरात्मा एव ब्रह्म इति तत् यदा ज्ञानं जायते तत् ज्ञानमेव साक्षात्कारः, ब्रह्म साक्षात्कारः। अतः अस्ति इति प्रथमपुरुष एकवचन रूपम् इदानीम् अस्मि इति परिणमते। तदेव अपरोक्षज्ञानं। ब्रह्म अस्ति, तद्ब्रह्म अहमस्मि इति उक्त्वा ज्ञाता ज्ञानं ज्ञेयम् इति त्रिपुटी भेदाः तत्र समाप्यन्ते। अस्ति इति उचेत् अस्ति, ब्रह्म अस्ति, अहमस्मि इत्युक्ते मत्तः ब्रह्म भिन्नं भवति। किन्तु अपरोक्षज्ञानेन ज्ञाता ज्ञानं ज्ञेयं च इति ये भेदाः, त्रिपुटी भेदाः वर्तन्ते, तस्य समाप्तिः भवति, जीवभावं नश्यति। अतः अहं ब्रह्म तद्ब्रह्म अस्मि, तज्ज्ञानमेव महावाक्येन जायते। यथा उच्यते लोके कथा, कश्चित् राजकुमारः आसीत्। सः बाल्यकालात् एव वने एव उषितवान्, किन्तु सः न जानाति अहम् अस्य राज्यस्य राजा इति। किन्तु सः जानाति राज्यं, तत्र राज्यमस्ति, राज्यस्य राजा कोऽपि आसीत् इति। किन्तु तस्य राज्यस्य राजा अहम् अस्मि इति न जानाति। यदा कश्चित् पुरुषः तं वदति त्वमेव सः तस्य राज्यस्य राजा असि, त्वम् असि राजकुमारः, त्वमेव असि इति यदा कश्चित् वदति, पूर्वं कश्चित् राजा अस्ति इति यत् ज्ञानम्, इदानीम् अहमेव राजा इति यथा भवति साक्षात्कारः, तद्वत् एव पूर्वं ब्रह्म अस्ति इति यत् ज्ञानम् आसीत् तद् ज्ञानम् इदानीम् आत्मसाक्षात्कारेण तद् ब्रह्म अहमस्मि इति भवति। तदेव अपरोक्षज्ञानम्। अपरोक्षज्ञानेन एव ब्रह्मसाक्षात्कारः एव अपरोक्षज्ञानम्। अहं ब्रह्म अस्मि इति तेन एव विचारः समाप्यते। अतः एषा तत्त्वविचारयात्रा अस्तितः आरभ्य अहं पर्यन्तम् अहम् अस्मि इति ज्ञाने समाप्यते। परोक्षज्ञानात् आरभ्य अपरोक्षज्ञाने समाप्यते। यावत् पर्यन्तं ब्रह्म अस्ति इति परोक्षज्ञानं वर्तते, तावत् पर्यन्तं द्वैतबुद्धिः अस्ति, अतः भयम् अस्ति, दुःखम् अस्ति, भेदः अस्ति, द्वैताधिभयं भवति। यदा अहं ब्रह्म अस्मि इति साक्षात्कारः भवति तदा एव भेदस्य नाशः भवति। भेदनाशेन, द्वैतबुद्धिनाशेन स्वात्मानन्दप्राप्तिः इत्युक्ते जीवन्मुक्तिः सिद्ध्यति। अतः आचार्येण
उक्तं परोक्षज्ञानम् अहं ब्रह्म अस्मि इति। तदेव लक्ष्यं, सदैव मुमुक्षोः लक्ष्यम्। अतः परोक्षज्ञानं प्राप्य तत्र मुमुक्षुणा तत्र एव न स्थातव्यं, किन्तु अग्रे अग्रे गत्वा विचारेण साक्षात्कारं कृत्वा एव एषा यात्रा समाप्यते। तावत्पर्यन्तं विचारः कर्तव्यः एव। अतः एव उक्तं साक्षात्कारः कः इति। ब्रह्म अहं ब्रह्म अस्मि इति यः साक्षात्कारः वर्तते, तावत्पर्यन्तं ब्रह्मानुभूतिपर्यन्तं विचारः कर्तव्यः। अतः तत्साक्षात्कारसिद्ध्यर्थम् आत्मतत्त्वं किं करणीयं विविच्यते इति अग्रिमे श्लोके अपि आचार्यः उक्तवान्। इदानीं टीका। विचारजन्या विद्या, विद्या कथं जायते? विचारेण। अतः विचारात् जायते। विचारजन्या विद्या परोक्षत्व अपरोक्षत्वभेदेन द्वेधा इति उक्तं। तयोः उभयोः स्वरूपं क्रमेण दर्शयति अस्ति ब्रह्मेति। विचारजन्या विद्या, सा विद्या द्वेधा भवति इति उक्तम्। परोक्ष विद्या अपरोक्ष विद्या इति परोक्षत्व अपरोक्षत्वभेदेन द्वेधा भवति, भवतः इति उक्तं। द्वेधा भवति। तयोः स्वरूपमपि किं स्वरूपं? ब्रह्म अस्ति इति ज्ञानं परोक्षज्ञानं, तद्ब्रह्म अहमस्मि इति ज्ञानम् अपरोक्षज्ञानम्। इदानीम् अग्रिमः श्लोकः 17तमः श्लोकः। तत्साक्षात्कारसिद्ध्यर्थम् आत्मतत्त्वं विविच्यते। साक्षात्कारसिद्ध्यर्थम् आत्मतत्त्वं विविच्यते। येनायं सर्वसंसारात् सद्य एव विमुच्यते। येनायं सर्वसंसारात् सद्य एव विमुच्यते। येन अयं सर्वसंसारात् सद्य एव विमुच्यते। तत् साक्षात्कारसिद्ध्यर्थम् आत्मतत्त्वं विविच्यते। तत् साक्षात्कारसिद्ध्यर्थम् आत्मतत्त्वं विविच्यते। अस्माभिः शास्त्रेण गुरुमुखात् उपदिष्टशास्त्रवाक्यैः आत्मतत्त्वं विविच्यते। येन अयम् इति जीवः सर्वसंसारात् सद्यः एव विमुच्यते। आत्मतत्त्वं विविच्यते। विविच् धातुः पृथक्करणे आत्मनः विवेचनम्। आत्मनः विवेचनं नाम किम्? आत्मा अनात्मा इत्युक्ते देहेन्द्रिय मनो बुद्धयः अनात्मनः। अतः आत्मा अनात्मना सह सम्बद्धः इव भासते। तदेव ग्रन्थिः, चित् जड ग्रन्थिः। अतः अत्र पंचकोश विवेकः अथवा दृक्दृश्य विवेकः क्रियते। पंचकोश विवेक द्वारा अथवा दृक्दृश्य इति याः प्रक्रियाः वर्तन्ते शास्त्रैः उपदिष्टाः सन्ति, ताभिः किं करणीयं? विचारः। यत् अहं पश्यामि, शरीरम् अहं पश्यामि, इन्द्रियाणि मनः अपि दृश्यम्, एते सर्वे दृश्यानि एव। एते सर्वे दृश्यानि। आत्मा सर्वदा दृक् भवति।
यत् दृश्यं तत् जडम् अहं द्रष्टा चेतन आत्मा इति विचार्य अनात्म वस्तुनः निराकरणं कृत्वा इत्युक्ते आत्मनः पृथक्करणं तदेव विवेचनम् रूपं दृश्यं लोचनं दृक् तदृश्यं दृक्तुमानसं दृश्यादिवृत्तयः साक्षी तत् दृगेव न तु दृश्यते इति यथा उक्तं दृश्य विवेके प्रथमश्लोकः आत्मनः पृथक्करणमेव विवेचनम् अत्र अतः एतदेव साधनं साध्यं साक्षात्कार ब्रह्मसाक्षात्कार ब्रह्मात्मैक्यबोधः तत्साक्षात्कार सिद्ध्यर्थं तदर्थं साधनं विवेचनम् तेन सर्वसंसारात् मुक्तिः संसारः सर्वसंसारः इति पदेन किं सूचितं कर्तृत्व भोक्तृत्व नाशः अहं कर्ता अहं भोक्ता अहं पुण्यवान् अहं पापी इति भ्रान्तिः वर्तते या भ्रान्तिः वर्तते तस्याः नाशः मुक्तिः संसारात् मुक्तिः तापत्रयनाशः आध्यात्मिक आदिदैविक आदिभौतिक दुःखानाम् उन्मूलनं संसारात् मुक्तिः अथवा भाष्यकारेण भाष्यकार वचनेन अविद्या काम कर्मनाशः भाष्ये दृष्टम् एतत् पदम् अविद्या काम कर्म नाशः अविद्यया कामः जायते कामात् कर्मणः जन्म मरणम् अतः अविद्या काम कर्म नाशः संसारस्य मूल बीजम् अविद्या भवति ततः एव कामः वर्तते ततः कर्म ततः जन्म मरण इति संसारचक्रं प्रवर्तते अतः विवेचनेन अविद्या नाशः अविद्यानाशे सति सर्वं नश्यति सर्वसंसारात् मुक्तिः कदा सिद्ध्यति सद्यः एव इति अयं शब्दः सद्यः इति शास्त्रे उच्यते सद्यो मुक्तिः जीवन्मुक्तिः सद्यो मुक्तिः फलं कदा मिलति सद्यः एव यदा बीज वपनेन फलं कदा प्राप्यते तत्तु बहु दिनान्ते एव फलं प्राप्यते प्रथमम् अंकुरः भवति अनन्तरं वृक्षरूपेण परिणमते अन्ते एव फलानि भवन्ति किन्तु तद्वत् एव कर्मणा यत् फलं प्राप्यते स्वर्गादिफलमपि मरणान्तरमेव भवति किन्तु आत्मज्ञानस्य फलं सद्यः एव इदानीमेव अस्मिन् जन्मनि एव अस्मिन् क्षणे एव अहं ब्रह्मास्मि इति अपरोक्ष ज्ञानं यदा निश्चयज्ञानं जायते तस्मिन् क्षणे एव अज्ञानवृत्तिः जीवः अपि सद्यो मुक्तिं प्राप्यते जीवः सद्यः मुक्तः भवति यथा कश्चित् प्रकोष्ठे अन्धकारः वर्तते अन्धकारस्य निवृत्तिः कथं भवति दीपज्वलेन अन्धकारस्य निवृत्तिः भवति दीपज्वलेन अन्धकारस्य निवृत्तिः भवति तत्र अन्धकार नाशनार्थं कालस्य अपेक्षा अस्ति वा नास्ति यदा दीपज्वलनं भवति तस्मिन् क्षणे एव अन्धकारस्य निवृत्तिः अन्धकारस्य नाशनं भवति प्रकाशस्य आगमनम् अन्धकारस्य नाशः युगपत् भवति तस्मिन् क्षणे एव तद्वदेव यथा ज्ञानं भवति तस्मिन् क्षणे एव यदा ज्ञानं भवति तस्मिन् क्षणे एव तदा एव
संसारात् विमुक्तिः समकाले एव मुक्तिः भवति। अतः उक्तं सर्वसंसारात् सद्यः एव मुक्तिः, सद्यः विमुच्यते संसारात्। तत् साक्षात्कार, तत् साक्षात्कार, तत् इत्युक्ते किं? पूर्वोक्तस्य अहं ब्रह्मास्मि इति साक्षात्कारस्य सिद्धये प्राप्तये आत्मतत्त्वम्, आत्मनः वास्तविकं तत्त्वं, तत् किं? सच्चित् आनंद रूपम् अहं ब्रह्म अस्मि इति विविच्यते। विवेकपूर्वं क्रियते विचारः। येन येन आत्म विचारेण अयम् अयम् इत्युक्ते जीवः, परिच्छिन्नः जीवः सर्वसंसारात्, जन्म मरण राग द्वेष सुख दुःखाद्यात्मक संसारात् सद्यः एव, सद्यः तत्काल एव, अस्मिन् क्षणे एव, काल विलंबनं विना एव विमुच्यते, मुक्तः भवति, जीवन्मुक्तः भवति। इदानीं टीका। एवं विध आत्म साक्षात्कार असाधारण कारणम् आत्मतत्व विवेचनं प्रतिजानीते। आत्मतत्व विवेचनं प्रतिजानीते आचार्यः। एवं विध आत्म साक्षात्कारस्य असाधारण कारणम् आत्मतत्व विवेचनमेव साक्षात्कारणं, तत् साक्षात्कारः इति उच्यते। येन साक्षात्कारेण, आत्म साक्षात्कारेण पुमान् मनुष्यः सद्यः एव, तत्क्षणे एव, तस्मिन् क्षणे एव, तात्कालिके एव विमुच्यते। तत् साक्षात्कार सिद्ध्यर्थमिति पूर्वेण अन्वयः should be connected to the previous। तत् साक्षात्कार सिद्ध्यर्थम्, येन संसारात् सद्यः मुच्यते, तत् साक्षात्कार सिद्ध्यर्थम् आत्मतत्त्वं विमुच्यते इति अर्थः भवतु। नेक्स्ट श्लोक we will see next class। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। हरिः ओम। श्री गुरुभ्यो नमः। हरिः ओम। धन्यवादः। धन्यवादः जी। धन्यवादः धन्यवादः गुरुजी। धन्यवादः धन्यवादः जी।